श्री कृष्ण कावेर्यानंदे श्री भगवत भागवताचार्य सन्निधि दक्षिणायने शरत्रदो आश्वेजमासे शुक्लपक्षेभ्यां सप्तम्यायां मासरः वासरस्तो शुभवासरे शुभनक्षत्रे शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमखिलाण्डकोटि ब्रह्माण्ड नायके भगवतो देवदेवोत्तमस्य जगत्कुटुम्बिनः जगत्रक्षणार्थमवते नानः कृपाकटाक्ष सिद्ध्यर्थे श्री महासरस्वती परिपूर्णानुग्रह कृपाकटाक्ष सिद्ध्यर्थे अस्य भक्तस्य यजमानस्यानाङ्गोत्रोद्भवस्य सिद्ध्यर्थे मम गृहे विद्या उद्योग व्यापार दिनदिनाभिवृद्ध्यर्थं श्रीमाग्धीश्वरी परिपूर्ण अनुग्रह श्रीमात्रे नमः। ओम ऐं ह्रीं श्रीं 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 श्रीमात्रे नमः। ओम ऐं ह्रीं श्रीमात्रे नमः। ओम ऐं ह्रीं श्रीं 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 दुर्गानि विश्वानावेव सिन्धं दुरितात्यग्निः तामग्निवर्णां तपसां ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गमान् स्वस्ति विरति दुर्गानि विश्वा भूश्च पृथ्वी बहुलान उर्वी भवतो गायतनयाय संयोः विश्वानि नो दुर्गः जातवेधस्सिन्धन्ननाभस्तात् सर्वपरिषदति दुर्गानि विश्वाक्ष्यामा देवो अतिदुरिताग्निः प्रत्योषिकमेभ्यो अध्वरे सनातत्सहोत्रारभ्यस्य दत्ते स्वाञ्जाग्नेतरभं विप्रयस्वाभ्यञ्जा सौभागमयजस्व गोविद्यस्तमयजोनिषिक्तं तवेत्रोष्टारणसञ्चरेमा अश्वभूर्वां भरमध्यादं हस्तिनाभप्रबोधिनी प्रियं देवीमवह्वये श्रीर्माधेवी विशतां शङ्केत्यरद्धिं ददातु मे शुक्तिपासां मलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभोधिमथवद्धिं च सर्वां निर्मुधमेरुहां गन्धद्वाराङ्गुरादरजान्यनिक्खादिक्लेशवसमी गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ध्यातलेना ममावह आर्द्रां विष्करणीं यष्टिं पिङ्गलां पद्ममालिनीं शुक्लां ध्यातलेना ममावह तां ममावह जातवेद लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतां गावो दाशोऽश्वान् विन्ध्येयं पुरुषाणहम् पद्मप्रिये पद्मे पद्महस्ते पद्मालये पद्मदलायताक्षी मेरारुष्टरसे पूर्वो देवदातुल सिद्धहासने विनियोगः अनन्तासनाः शिवब्रह्मणि प्रमाणात्मा देवता देवी गायत्री सिद्धः प्राणायामे विनियोगः दावुलं प्राणायामं देवी ओम भवं नमः ओम स्वाहा ओम नमः ओम नमः ओम तपः ओम सत्यं ओम तक्षणगर्वणे यम्बर्को देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपो ज्योतिरतं मृतं ब्रह्मभवस्वरोम शुभाद्यार्थं दशमे शोभने मङ्गले मुहूर्तेऽत्र भव्यायां जुह्वाद्वीपे भरतवर्षे भरतखण्डे दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे
श्री कृष्ण कावेर्यो अनन्तदेशे भगवद्भागवताचार्यो अस्मिन् वृद्धमानस्य व्यवहारराचान्द्रमाणेन श्री प्रभवादि पुष्टिसंवत्सराणां मध्ये श्री विश्वावसो नाम संवत्सरे दक्षिणायने शरदृतौ आश्वेजमासे शुक्लपक्षेभ्यां सप्तम्यायां वासरः प्रचोदयात् ॐ श्रीं ह्रीं नमः ॐ श्रीं श्रीं नमः ॐ श्रीं श्रीं नमः ॐ श्रीं श्रीं नमः ॐ श्रीं श्रीं नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह चाम्मावह जातवेदो लक्ष्मीमनवगामिनी यस्यां हिरण्यं बिम्बेयं कामश्वं पुरैषकां कांसो स्मितां हिरण्यप्राकारामाद्रां करन्ते कृतां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहो पद्मये श्रियम् केन्द्रां प्रधातां यशसा ज्वलन्ते श्रियं लोके देवदुष्टामुधारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वामृणे इत्यवर्णे तपसा जातो वनस्पतिस्तव वृक्षो निबिल्वः तस्य फलानि तपसानुदन्त्वमायान्तरायाश्च बाह्या लक्ष्मीः उपैमा प्रादुर्भवतास्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुप्तिभासां मलाङ्गेष्टां लक्ष्मीं नाशयाम्यहम् अभो श्रियं वासय मे कुले मातरं पद्मवारिणी नापसृजन्तस्निग्धादिक्लीडवसमे गृहे देवीं मातरं श्रियं वासय मे कुले नाट्यां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदामनावः आद्यां यः करणीं यस्ते पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदामनावः ताम् आवह जातवेदो लक्ष्मीमनवगामिनी यस्यां हिरण्यं प्रमोदां दामोदाशोष्वान् विन्येयं पुरशानहम् पद्मप्रियपत्नी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं महि सन्निधत्सा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि ब्रह्मालक्ष्मीं प्रचोदयात् ఓం శాంతి ఎవరున్నా పెట్టుకోండి ఆ పొట్టంతా తెచ్చి అమ్మవారికి సమర్పించాలి श्री महासरस्वती देवता विद्यते भक्तस्याय मानस्यानां गोत्रफलस्यां గోత్రనామాలు ఉపయోగించుకోండి ఈ యొక్క సంకల్పాన్ని వారికి విన్నపం చేయండి చెప్పండి अस्माकं मम कुटुम्बानां क्षेमाय मोक्षादि चतुर्विधा फला पुरुषार्थ सिद्ध्यर्थे श्री जगदम्बिका परिपूर्ण अनुग्रह श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः
ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः यदोरितः दिवेदः सनःपरिषदति दुर्गानि विश्वानावेव सिद्धं दरिदाचग्निः तामग्निवर्णात् तपसान्वरन्ते वैरोचने कर्मफले दृष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानद्य अस्मान् स्वस्तिभिरति दुर्गाणीश्वा भूश्चपृथिवी पहलानोरुणे भवातोकायतनयायिन्योः विश्वानि नो दुर्गः जातवेधस्सिन्धुर्ननावापरितादिवर्षे अग्ने अत्रिवन्मनसा गणाना अस्माकं भाग्यविददातनूनां पुटराचितकं सहमानमग्रमद्दिगं भवेमा परमासनस्तात् सर्वरामणीः यस्याभिरन्विध्ये यङ्गाश्वं पुरुषाणः श्वलोकामजनज्ञानं हस्तिनाथ प्रभोदिनी प्रियं देवी भवत्वये श्रीमादेवी निदा रामसो स्थिराभिरन्यप्राकारामाद्धां दन्दे भक्तामपजन्ते सन्ने श्रीरामत्वननाथां भवत्वये श्रियं चिन्धां प्रकाशामि सदा जनन्ते श्रियं लोकस्पतिस्तवरक्षोदरीमः तस्य मनानगरधानन्दमायातलायाश्च बाह्या लक्ष्मीः उपैतवां देवरगत्ये चिञ्चमयदासः राधर्मोदास्मिराश्रयस्मिन्येतदग्निकदात्मे शुक्तिवासामराध्यस्तां लक्ष्मीं नाशियाम्यहम् अभूतमधिबुद्धिना सर्वाणि नदमेकः गन्धद्वारान्तरागरजान्तिमस्ताङ्करीः ईश्वरीं मनपगामिनीं यस्यां हिरण्मयीं प्रभूतां भावनाभवसां नित्येयं प्रजानहम् पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मराजनाक्षी विश्वप्रिये विष्णुमनोनुकूले पद्मावद्भक्तिहिरण्यवद्वान् ओम महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् नमस्काराలు చేసుకోండి ఆశీర్వదించండి పైకి తీస్తాను నన్ను తీయలేదా తీసాను నేను తీసిన తర్వాత